भूमिश्च स्वर्गादपि गरीयसी आम जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। परम सम्मान्य मुख्यातिथि महोदया, प्राचार्य महोदया, समादरणीय आगंतुक महोदया, गुरुवर्या, मातृपितृशतृजना मम भ्रातरः स्वसरश्च अद्याहं भवतां श्रीमतां समक्षे पञ्चसप्ततितमे आयोजिते अस्मिन् गणतन्त्रदिवसे किञ्चित् वक्तुकामा अस्मि। श्रद्धाभाव पुष्पाञ्जलिं भारत जन्मभूमिं प्रति समर्पयितुं वाञ्छामि। चिरकालीनायाः पराधीनतायाः अनन्तरं सप्तचत्वारिंशदधिक-ऊनविंशतिशततमे ईस्वीयाब्दे भारतं स्वतन्त्रं जातम्। 50-अधिक-ऊनविंशतिशततमे वर्षे जनवरी मासस्य षड्विंशायां तारिकायाम् अस्माकं संविधानं सञ्चालितं जातम्। तदैव भारतं पूर्णरूपेण स्वतन्त्रं जातम्। तस्मात् दिनादारभ्य भारते गणतन्त्रराष्ट्रस्य स्थापना अभवत्। एतदर्थं वयं प्रतिवर्षं जनवरी मासस्य षड्विंशदिनाङ्कः महोत्सवम् अतिहर्षेण कुर्मः। प्रिय बान्धवाः, राष्ट्रस्य शासनं शान्तिपूर्णतया सकुशलं सञ्चालयितुं संविधानस्य निर्माणम् आवश्यकं वर्तते। अतः संविधानस्य निर्माणम् अभवत्। नवनिर्मितस्य अस्माकं स्वतन्त्रभारतस्य संविधानप्रारूपसमितेः सभापतिः डॉक्टर भीमराव अम्बेडकरः आसीत्। अस्याः संविधानसभायाः प्रथमः अध्यक्षः देशरत्नः डॉक्टर राजेन्द्र प्रसादः चयनितः जातः। दिवसोऽयं यथासमयं प्रतिवर्षम् आगत्य अस्मान् उत्साहितं उद्वेलितं च करोति। नवशक्तिं सञ्चारयति दिवसोऽयम्। अस्माकं प्रतिज्ञायाः स्मरणं कारयति गणतन्त्रदिवसे। मान्यवराः, अस्मिन् दिने राष्ट्रस्य सर्वे वर्गाः स्वस्वनगरेषु महदुत्साहेन सोल्लासञ्च इमं समारोहं समायोजयन्ति। सर्वे अधिकारिणः देशेषु सर्वेषु कार्यालयेषु संस्थानेषु च भारतस्य त्रिरञ्जितध्वजारोहणं कुर्वन्ति। सांस्कृतिककार्यक्रमे जनानां मनोरञ्जनं भारतवासिभिः क्रियते। राजधान्यां दिल्लीनगर्याम् उत्सवोऽयं विशेषः समः भवति। राष्ट्रपति महोदयः मृत्युयानेन आगत्य ध्वजारोहणं कुर्वन्ति। सहस्राणां निर्घोषेण राष्ट्रपति महोदयस्य अभिनन्दनं जायते। जल थल वायुसैनिकाः पथप्रदर्शनं कुर्वन्ति, राष्ट्रध्वजं प्रणमन्ति च। भारतवासिनां कृते राष्ट्रपति महोदयः सन्देशमपि उद्घोषयति। श्रीमतः लोकमान्य तिलकस्य गुरुमन्त्रः स्वतन्त्रता अस्माकं जन्मसिद्धाधिकारः, स्वतन्त्रता अस्माकं जन्मसिद्धाधिकारः इत्यस्य स्मरणं राष्ट्रपति महोदयः जनान् कारयति। प्रियजनाः, भारतीय जनप्रतिनिधिः एव राष्ट्रपति निर्वाचनं कुर्वन्ति। राष्ट्रपति संविधानस्य विधिनिर्माता, संविधानस्य च स्वामी अस्ति। अस्य दिवसस्य महत्त्वं संविधानस्य घोषणा अस्ति। सा कीदृशी घोषणा? धर्मनिरपेक्षराष्ट्रस्य घोषणा, साम्प्रदायिकतायाः विरोधस्य घोषणा, उच्च-नीच, धनी-निर्धन, लघु-श्रेष्ठ-विषमतानां विनाशस्य घोषणा। नियमानुसारेण सर्वे जनाः समानाः सन्ति। समतायाः, स्नेहस्य, भ्रातृत्वस्य घोषणा। सर्वे विकासस्य, समानावसर, शिक्षायाः, आजीविकायाः च समानाधिकारस्य घोषणा। अस्य गणतन्त्रस्य पृष्ठभूमौ तिलक-गोखले, महात्मा गान्धी, पंडित जवाहरलाल नेहरू, नेताजी सुभाष चन्द्र बोस, डॉक्टर राजेन्द्र प्रसाद इति महापुरुषाणां राष्ट्रभावनानां साधना तपश्चर्या च अस्ति। वस्तुतः अयं